श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डं 42 सर्गः किङ्करनिषूदनम्। ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूवुस्त्राससम्भ्रान्ताः सर्वे लङ्कानिवासिनः विद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणः रक्षसां च निमित्तानि क्रूराणि प्रतिपेदिरे। ततो गतायां निद्रायां राक्षस्यो विकृताननाः तद्वनं ददृशुर्भग्नं तं च वीरं महाकपिं सता दृष्ट्वा महाबाहुर्महासत्त्वो महाबलः चकारसु महद्रूपं राक्षसीनां भयावहम्। ततस्तं गिरिसङ्काशम् अतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा पप्रच्चुर्जनकात्मजां कोऽयं कस्य कुतो वायं किं निमित्तमिहागतः कथं त्वया सहानेन संवादकृत इत्युत आचक्ष्वनो विशालाक्षी मा भूत्ते सुभगे भयं संवादमसितापाङ्गे त्वया किं कृतवानयम् अताब्रवीत्तदा साध्वी सीता सर्वाङ्गसुन्दरी रक्षसां कामरूपाणां विज्ञाने मम का गतिः यूयमेवाभिजानीत योऽयं यद्वा करिष्यति अहिरेव ह्यहेः पादान् विजानाति न संशयः अहमप्यस्य भीतास्मि नैनं जानामि कोऽन्वयं वेद्मि राक्षसमेवैनं कामरूपिणमागतं वैदेह्यावचनं श्रुत्वा राक्षस्यो विद्रुतादिशः स्थिताः काश्चिद्गताः काश्चिद् रावणाय निवेदितुं रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीमम् आख्यातुमुपचक्रमुः अशोकवनिका मध्ये राजन् भीमवपुः कपिः सीतया कृतसंवादः तिष्ठत्यमितविक्रमः न च तं जानकी सीता हरिं हरिणलोचना अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति वासवस्य भवेद्दूतो दूतो वैश्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया तेन त्वद्भुतरूपेण यत्तत्तव मनोहरं नानामृगगणाकीर्णं प्रमृष्टं प्रमदावनं न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः यत्र सा जानकी सीता स तेन न विनाशितः जानकी रक्षणार्थं वा श्रमाद्वा नोपलक्ष्यते अथवा कश्रमस्तस्य सैव तेनाभिरक्षिता चारुपल्लवपुष्पाढ्यं यं सीता स्वयमास्थिता प्रवृद्धशिंशुपावृक्षः स च तेनाभिरक्षितः तस्योग्ररूपस्योग्रं त्वं दण्डमाज्ञातुमर्हसि सीता सम्भाषिता येन तद्वनं च विनाशितं मनः परिगृहीतां तां तव रक्षो गणेश्वर कः सीतामभिभाषेत यो न स्यात् त्यक्तजीवितः राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः हुताग्निरिव जज्वाल कोपसंवर्तिते क्षणः तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन्नस्रबिन्धवः दीप्ताभ्यामिव दीपाभ्यां सार्चिषस्नेहबिन्दवः आत्मनः सदृशान् शूरान् किङ्करान्नाम राक्षसान् व्याधिदेश महातेजा निग्रहार्थं हनूमतः तेषामशीतिसाहस्रं किङ्कराणां तरस्विनां निर्ययुर्भवनात् तस्मात् कूटमुद्गरपाणयः महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनुमद्ग्रहणोन्मुखाः ते कपिं तं समासाद्य तोरणस्
तम् अवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकं ते गदाभिर्विचित्राभिः परिगैः काञ्चनाङ्गदैः आजग्नुर्वानरश्रेष्ठं शरैश्चादित्यसन्निभैः मुद्गरैः पट्टसैः शूलैः प्रासतोमरशक्तिभिः परिवार्य हनूमन्तं सहसा तस्तुरग्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षितवाविध्यलाङ्गूलं ननाद च महास्वनं स भूत्वा सुमहाकायो हनुमान् मारुतात्मजः दृष्टमास्फोटयामास लङ्कां शब्देन पूरयन् तस्या स्फोटितशब्देन महता चानुनादिना पेतुर्विहङ्गा गगनात् उच्चैश्चेदमघोषयत् जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां तस्य सन्नादशब्देन ते भवन् भयशङ्किताः ददृशुश्च हनूमन्तं सन्ध्यामेघमिवोन्नतं स्वामि सन्देशनिःशङ्काः ततस्ते राक्षसाः कपिं चित्रैः प्रहरणैः भीमैः अभिपेतुः सहस्रशः सतैः परिवृतः शूरैः सर्वतः स महाबलः आससादाय संभीमम् परिघं तोरणाश्रितं सतं परिघमादाय जघान च निशाचरान् सपन्नगमिवादाय स्फुरन्तं विनतासुतः विचचाराम्बरे वीरः परिगृह्य च मारुतिः सहत्वा राक्षसान् वीरान् किङ्करान् मारुतात्मजः युद्धकाङ्क्षी पुनर्वीरः तोरणं समुपाश्रितः ततस्तस्माद्भयान्मुक्ताः कतिचित्तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन् स राक्षसानां निहतं महद्बलं निशम्य राजा परिवृत्तलोचनः समादिदेशाप्रतिमं पराक्रमे प्रहस्तपुत्रं समरे सुदुर्जयम् इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये श्रीमत्सुन्दरकाण्डे 24 सर्गः।